Chapter 13, the Yoga of Discrimination between the field and the knower of the field. 34 verses. अथ त्रयोदशोऽध्यायः। अथ त्रयोदशोऽध्यायः। क्षेत्रक्षेत्रज्ञविभागयोगः। क्षेत्रक्षेत्रज्ञविभागयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। इदं शरीरं कौन्तेय। इदं शरीरं कौन्तेय। इदं शरीरं कौन्तेय। क्षेत्रमित्यभिधीयते। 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 एतद्यो वेत्ति तं प्राहुः। एतद्यो वेत्ति तं प्राहुः। एतद्यो वेत्ति तं प्राहुः। क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि। क्षेत्रज्ञं चापि मां विद्धि। क्षेत्रज्ञं चापि मां विद्धि। सर्वक्षेत्रेषु भारत। सर्वक्षेत्रेषु भारत। सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोर्ज्ञानम्। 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 यत्तज्ज्ञानं मतं मम। यत्तज्ज्ञानं मतं मम। यत्तज्ज्ञानं मतं मम। तत्क्षेत्रं यच्च यादृक् च। तत्क्षेत्रं यच्च यादृक् च। तत्क्षेत्रं यच्च यादृक् च। यद्विकारि यतश्च यत्। यद्विकारि यतश्च यत्। यद्विकारि यतश्च यत्। स च यो यत्प्रभावश्च। स च यो यत्प्रभावश्च। स च यो यत्प्रभावश्च। तत्समासेन मे शृणु। तत्समासेन मे शृणु। तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतम्। ऋषिभिर्बहुधा गीतम्। ऋषिभिर्बहुधा गीतम्। छन्दोभिर्विविधैः पृथक्। छन्दोभिर्विविधैः पृथक्। छन्दोभिर्विविधैः पृथक्। ब्रह्मसूत्रपदैश्चैव। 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 हेतुमद्भिर्विनिश्चितैः। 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 महाभूतान्यहङ्कारो। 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 बुद्धिरव्यक्तमेव च। बुद्धिरव्यक्तमेव च। बुद्धिरव्यक्तमेव च। इन्द्रियाणि दशैकञ्च। इन्द्रियाणि दशैकञ्च। इन्द्रियाणि दशैकञ्च। पञ्चचेन्द्रियगोचराः। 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 इच्छा द्वेषः सुखं दुःखम्। इच्छा द्वेषः सुखं दुःखम्। इच्छा द्वेषः सुखं दुःखम्। सङ्घातश्चेतना धृतिः। सङ्घातश्चेतना धृतिः। सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन। एतत् क्षेत्रं समासेन। एतत् क्षेत्रं समासेन। सविकारमुदाहृतम्। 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 अमानित्वमदम्भित्वम्। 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 अहिंसा क्षान्तिरार्जवम्। अहिंसा क्षान्तिरार्जवम्। अहिंसा क्षान्तिरार्जवम्। आचार्योपासनं शौचम्। आचार्योपासनं शौचम्। आचार्योपासनं शौचम्। स्थैर्यमात्मविनिग्रहः। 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 इन्द्रियार्थेषु वैराग्यम्। इन्द्रियार्थेषु वैराग्यम्। इन्द्रियार्थेषु वैराग्यम्। अनहङ्कार एव च। अनहङ्कार एव च। अनहङ्कार एव च। जन्म मृत्यु जरा व्याधि। जन्म मृत्युजरा व्याधि जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम्। दुःखदोषानुदर्शनम् दुःखदोषानुदर्शनम्। असक्तिरनभिष्वङ्गः। असक्तिरनभिष्वङ्गः असक्तिरनभिष्वङ्गः। पुत्रदारगृहादिषु। पुत्रदारगृहादिषु पुत्रदारगृहादिषु। नित्यम् च समचित्तत्वम्। नित्यम् च समचित्तत्वम् नित्यम् च समचित्तत्वम्। इष्टानिष्टोपपत्तिषु। इष्टानिष्टोपपत्तिषु इष्टानिष्टोपपत्तिषु। मयि चानन्ययोगेन। मयि चानन्ययोगेन मयि चानन्ययोगेन। भक्तिरव्यभिचारिणी। भक्तिरव्यभिचारिणी भक्तिरव्यभिचारिणी। विविक्तदेशसेवित्वम्। विविक्तदेशसेवित्वम् विविक्तदेशसेवित्वम्। अरतिर्जनसंसदि। अरतिर्जनसंसदि अरतिर्जनसंसदि। अध्यात्मज्ञाननित्यत्वम्। अध्यात्मज्ञाननित्यत्वम् अध्यात्मज्ञाननित्यत्वम्। तत्त्वज्ञानार्थदर्शनम्। तत्त्वज्ञानार्थदर्शनम् तत्त्वज्ञानार्थदर्शनम्। एतज्ज्ञानमिति प्रोक्तम्। एतज्ज्ञानमिति प्रोक्तम् एतज्ज्ञानमिति प्रोक्तम्। अज्ञानं यदतोऽन्यथा। अज्ञानं यदतोऽन्यथा अज्ञानं यदतोऽन्यथा। ज्ञेयं यत्तत् प्रवक्ष्यामि। ज्ञेयं यत्तत् प्रवक्ष्यामि ज्ञेयं यत्तत् प्रवक्ष्यामि। यज्ञात्वामृतमश्नुते। यज्ञात्वामृतमश्नुते यज्ञात्वामृतमश्नुते। अनादिमत्परं ब्रह्म। अनादिमत्परं ब्रह्म अनादिमत्परं ब्रह्म। न सत्तन्नासदुच्यते। न सत्तन्नासदुच्यते न सत्तन्नासदुच्यते। सर्वतः पाणिपादं तत्। सर्वतः पाणिपादं तत् सर्वतः पाणिपादं तत्। सर्वतोक्षिशिरोमुखम्। सर्वतोक्षिशिरोमुखम् सर्वतोक्षिशिरोमुखम्। सर्वतः श्रुतिमल्लोके। सर्वतः श्रुतिमल्लोके सर्वतः श्रुतिमल्लोके। सर्वमावृत्य तिष्ठति। सर्वमावृत्य तिष्ठति सर्वमावृत्य तिष्ठति। सर्वेन्द्रियगुणाभासम्। सर्वेन्द्रियगुणाभासम् सर्वेन्द्रियगुणाभासम्। सर्वेन्द्रियविवर्जितम्। सर्वेन्द्रियविवर्जितम् सर्वेन्द्रियविवर्जितम्। असक्तं सर्वभृच्चैव। असक्तं सर्वभृच्चैव असक्तं सर्वभृच्चैव। निर्गुणं गुणभोक्तृ च। निर्गुणं गुणभोक्तृ च निर्गुणं गुणभोक्तृ च। बहिरन्तश्च भूतानां। बहिरन्तश्च भूतानां बहिरन्तश्च भूतानाम्। अचरं चरमेव च। अचरं चरमेव च अचरं चरमेव च। सूक्ष्मत्वात् तदविज्ञेयम्। सूक्ष्मत्वात् तदविज्ञेयम् सूक्ष्मत्वात् तदविज्ञेयम्। दूरस्थं चान्तिके च तत्। दूरस्थं चान्तिके च तत् दूरस्थं चान्तिके च तत्। अविभक्तं च भूतेषु। अविभक्तं च भूतेषु अविभक्तं च भूतेषु। विभक्तमिव च स्थितम्। विभक्तमिव च स्थितम् विभक्तमिव च स्थितम्। भूतभर्तृ च तज्ज्ञेयम्। भूतभर्तृ च तज्ज्ञेयम् भूतभर्तृ च तज्ज्ञेयम्। ग्रसिष्णु प्रभविष्णु च। ग्रसिष्णु प्रभविष्णु च ग्रसिष्णु प्रभविष्णु च। ज्योतिषामपि तज्ज्योतिः। ज्योतिषामपि तज्ज्योतिः ज्योतिषामपि तज्ज्योतिः। तमसः परमुच्यते। तमसः परमुच्यते तमसः परमुच्यते। ज्ञानं ज्ञेयं ज्ञानगम्यम्। ज्ञानं ज्ञेयं ज्ञानगम्यम्। ज्ञानं ज्ञेयं ज्ञानगम्यम्। हृदि सर्वस्य विष्ठितम्। हृदि सर्वस्य विष्ठितम्। हृदि सर्वस्य विष्ठितम्। इति क्षेत्रं तथा ज्ञानम्। इति क्षेत्रं तथा ज्ञानम्। इति क्षेत्रं तथा ज्ञानम्। ज्ञेयं चोक्तं समासतः। ज्ञेयं चोक्तं समासतः। ज्ञेयं चोक्तं समासतः। मद्भक्त एतद्विज्ञाय। मद्भक्त एतद्विज्ञाय। मद्भक्त एतद्विज्ञाय। मद्भावायोपपद्यते। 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 प्रकृतिं पुरुषं चैव। प्रकृतिं पुरुषं चैव। प्रकृतिं पुरुषं चैव। विध्यनादि उभावपि। विध्यनादि उभावपि। विध्यनादि उभावपि। विकारांश्च गुणांश्चैव। विकारांश्च गुणांश्चैव। विकारांश्च गुणांश्चैव। विद्धि प्रकृतिसम्भवान्। विद्धि प्रकृतिसम्भवान्। विद्धि प्रकृतिसम्भवान्। कार्यकरणकर्तृत्वे। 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 हेतुः प्रकृतिरुच्यते। हेतुः प्रकृतिरुच्यते। हेतुः प्रकृतिरुच्यते। पुरुषः सुखदुःखानाम्। पुरुषः सुखदुःखानाम्। पुरुषः सुखदुःखानाम्। भोक्तृत्वे हेतुरुच्यते। भोक्तृत्वे हेतुरुच्यते। भोक्तृत्वे हेतुरुच्यते। पुरुषः प्रकृतिस्थो हि। पुरुषः प्रकृतिस्थो हि। पुरुषः प्रकृतिस्थो हि। भुङ्क्ते प्रकृतिजान् गुणान्। भुङ्क्ते प्रकृतिजान् गुणान्। भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसङ्गोऽस्य। कारणं गुणसङ्गोऽस्य। कारणं गुणसङ्गोऽस्य। सदसद्यो निजन्मसु। सदसद्यो निजन्मसु। सदसद्यो निजन्मसु। उपद्रष्टानुमन्ता च। उपद्रष्टानुमन्ता च। उपद्रष्टानुमन्ता च। भर्ता भोक्ता महेश्वरः। भर्ता भोक्ता महेश्वरः। भर्ता भोक्ता महेश्वरः। परमात्मेति चाप्युक्तो। परमात्मेति चाप्युक्तो। परमात्मेति चाप्युक्तो। देहेऽस्मिन् पुरुषः परः। देहेऽस्मिन् पुरुषः परः। देहेऽस्मिन् पुरुषः परः। य एवं वेत्ति पुरुषम्। य एवं वेत्ति पुरुषम्। य एवं वेत्ति पुरुषम्। प्रकृतिं च गुणैः सह। प्रकृतिं च गुणैः सह। प्रकृतिं च गुणैः सह। सर्वथा वर्तमानोऽपि। सर्वथा वर्तमानोऽपि। सर्वथा वर्तमानोऽपि। न स भूयोऽभिजायते। न स भूयोऽभिजायते। न स भूयोऽभिजायते। ध्यानेनात्मनि पश्यन्ति। ध्यानेनात्मनि पश्यन्ति। ध्यानेनात्मनि पश्यन्ति। केचिदात्मानमात्मना। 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 अन्ये साङ्ख्येन योगेन। अन्ये साङ्ख्येन योगेन। अन्ये साङ्ख्येन योगेन। कर्मयोगेन चापरे। कर्मयोगेन चापरे। कर्मयोगेन चापरे। अन्ये त्वेवमजानन्तः। अन्ये त्वेवमजानन्तः। अन्ये त्वेवमजानन्तः। श्रुत्वान्येभ्य उपासते। श्रुत्वान्येभ्य उपासते। श्रुत्वान्येभ्य उपासते। तेऽपि चातितरन्त्येव। तेऽपि चातितरन्त्येव। तेऽपि चातितरन्त्येव। मृत्युं श्रुतिपरायणाः। मृत्युं श्रुतिपरायणाः। मृत्युं श्रुतिपरायणाः। यावत् सञ्जायते किञ्चित्। यावत् सञ्जायते किञ्चित्। यावत् सञ्जायते किञ्चित्। सत्त्वं स्थावरजङ्गमम्। सत्त्वं स्थावरजङ्गमम्। सत्त्वं स्थावरजङ्गमम्। क्षेत्रक्षेत्रज्ञसंयोगात्। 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 तद्विद्धि भरतर्षभ। तद्विद्धि भरतर्षभ। तद्विद्धि भरतर्षभ। समं सर्वेषु भूतेषु। समं सर्वेषु भूतेषु। समं सर्वेषु भूतेषु। तिष्ठन्तं परमेश्वरम्। तिष्ठन्तं परमेश्वरम्। तिष्ठन्तं परमेश्वरम्। विनश्यत्स्व विनश्यन्तम्। विनश्यत्स्व विनश्यन्तम्। विनश्यत्स्व विनश्यन्तम्। यः पश्यति स पश्यति। यः पश्यति स पश्यति। यः पश्यति स पश्यति। समं पश्यन् हि सर्वत्र। समं पश्यन् हि सर्वत्र। समं पश्यन् हि सर्वत्र। समवस्थितमीश्वरम्। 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 न हि नस्त्यात्मनात्मानम्। न हि नस्त्यात्मनात्मानम्। न हि नस्त्यात्मनात्मानम्। ततो याति पराङ्गतिम्। ततो याति पराङ्गतिम्। ततो याति पराङ्गतिम्। प्रकृत्यैव च कर्माणि। प्रकृत्यैव च कर्माणि। प्रकृत्यैव च कर्माणि। क्रियमाणानि सर्वशः। क्रियमाणानि सर्वशः। क्रियमाणानि सर्वशः। यः पश्यति तथात्मानम्। यः पश्यति तथात्मानम्। यः पश्यति तथात्मानम्। अकर्तारं स पश्यति। अकर्तारं स पश्यति। अकर्तारं स पश्यति। यदा भूतपृथग्भावम्। यदा भूतपृथग्भावम्। यदा भूतपृथग्भावम्। एकस्थमनुपश्यति। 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 तत एव च विस्तारम्। तत एव च विस्तारम्। तत एव च विस्तारम्। ब्रह्म सम्पद्यते तदा। ब्रह्म सम्पद्यते तदा। ब्रह्म सम्पद्यते तदा। अनादित्वान् निर्गुणत्वात्। अनादित्वान् निर्गुणत्वात्। अनादित्वान् निर्गुणत्वात्। परमात्मायमव्ययः। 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 शरीरस्थोऽपि कौन्तेय। शरीरस्थोऽपि कौन्तेय। शरीरस्थोऽपि कौन्तेय। न करोति न लिप्यते। न करोति न लिप्यते। न करोति न लिप्यते। यथा सर्वगतं सौक्ष्म्यात्। यथा सर्वगतं सौक्ष्म्यात्। यथा सर्वगतं सौक्ष्म्यात्। आकाशं नोपलिप्यते। आकाशं नोपलिप्यते। आकाशं नोपलिप्यते। सर्वत्रावस्थितो देहे। सर्वत्रावस्थितो देहे। सर्वत्रावस्थितो देहे। तथात्मानोपलिप्यते। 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 यथा प्रकाशयत्येकः। यथा प्रकाशयत्येकः। यथा प्रकाशयत्येकः। कृत्स्नं लोकमिमं रविः। कृत्स्नं लोकमिमं रविः। कृत्स्नं लोकमिमं रविः। क्षेत्रं क्षेत्री तथा कृत्स्नं। क्षेत्रं क्षेत्री तथा कृत्स्नं। क्षेत्रं क्षेत्री तथा कृत्स्नं। प्रकाशयति भारत। प्रकाशयति भारत। प्रकाशयति भारत। क्षेत्रक्षेत्रज्ञयोरेवम्। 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 अन्तरं ज्ञानचक्षुषा। अन्तरं ज्ञानचक्षुषा। अन्तरं ज्ञानचक्षुषा। भूतप्रकृतिमोक्षं च। भूतप्रकृतिमोक्षं च। भूतप्रकृतिमोक्षं च। ये विदुर्यान्ति ते परम्। ये विदुर्यान्ति ते परम्। ये विदुर्यान्ति ते परम्। ॐ तत्सत्। ॐ तत्सत्। इति श्रीमद्भगवद्गीतासु इति श्रीमद्भगवद्गीतासु उपनिषत्सु उपनिषत्सु ब्रह्मविद्यायाम् ब्रह्मविद्यायाम् योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः। त्रयोदशोऽध्यायः। Chapter 14, the Yoga of Division of Three Gunas, 27 verses. अथ चतुर्दशोऽध्यायः। अथ चतुर्दशोऽध्यायः। गुणत्रयविभागयोगः। गुणत्रयविभागयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। परम् भूयः प्रवक्ष्यामि। परम् भूयः प्रवक्ष्यामि। परम् भूयः प्रवक्ष्यामि। ज्ञानानाम् ज्ञानमुत्तमम्। ज्ञानानाम् ज्ञानमुत्तमम्। ज्ञानानाम् ज्ञानमुत्तमम्। यज्ञात्वा मुनयः सर्वे। यज्ञात्वा मुनयः सर्वे। यज्ञात्वा मुनयः सर्वे। पराम् सिद्धिमितो गताः। पराम् सिद्धिमितो गताः। पराम् सिद्धिमितो गताः। इदम् ज्ञानमुपाश्रित्य। इदम् ज्ञानमुपाश्रित्य। इदम् ज्ञानमुपाश्रित्य। मम साधर्म्यमागताः। मम साधर्म्यमागताः। मम साधर्म्यमागताः। सर्गेऽपि नोपजायन्ते। सर्गेऽपि नोपजायन्ते। सर्गेऽपि नोपजायन्ते। प्रलये न व्यथन्ति च। प्रलये न व्यथन्ति च। प्रलये न व्यथन्ति च। मम यो निर्महद्ब्रह्म। मम यो निर्महद्ब्रह्म। मम यो निर्महद्ब्रह्म। तस्मिन् गर्भं दधाम्यहम्। तस्मिन् गर्भं दधाम्यहम्। तस्मिन् गर्भं दधाम्यहम्। सम्भवः सर्वभूतानां। सम्भवः सर्वभूतानां। सम्भवः सर्वभूतानां। ततो भवति भारत। ततो भवति भारत। ततो भवति भारत। सर्वयोनिषु कौन्तेय। सर्वयोनिषु कौन्तेय। सर्वयोनिषु कौन्तेय। मूर्तयः सम्भवन्ति याः। मूर्तयः सम्भवन्ति याः। मूर्तयः सम्भवन्ति याः। तासां ब्रह्म महद्योनिः। तासां ब्रह्म महद्योनिः। तासां ब्रह्म महद्योनिः। अहं बीजप्रदः पिता। अहं बीजप्रदः पिता। अहं बीजप्रदः पिता। सत्त्वं रजस्तम इति। सत्त्वं रजस्तम इति। सत्त्वं रजस्तम इति। गुणाः प्रकृतिसम्भवाः। गुणाः प्रकृतिसम्भवाः। गुणाः प्रकृतिसम्भवाः। निबध्नन्ति महाबाहो। निबध्नन्ति महाबाहो। निबध्नन्ति महाबाहो। देहे देहिनमव्ययम्। देहे देहिनमव्ययम्। देहे देहिनमव्ययम्। तत्र सत्त्वं निर्मलत्वात्। तत्र सत्त्वं निर्मलत्वात्। तत्र सत्त्वं निर्मलत्वात्। प्रकाशकमनामयम्। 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 सुखसङ्गेन बध्नाति। सुखसङ्गेन बध्नाति। सुखसङ्गेन बध्नाति। ज्ञानसङ्गेन चानघा। ज्ञानसङ्गेन चानघा। ज्ञानसङ्गेन चानघा। रजोरागात्मकं विद्धि। रजोरागात्मकं विद्धि। रजोरागात्मकं विद्धि। तृष्णासङ्गसमुद्भवम्। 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 तन्निबध्नाति कौन्तेय। तन्निबध्नाति कौन्तेय। तन्निबध्नाति कौन्तेय। कर्मसङ्गेन देहिनम्। कर्मसङ्गेन देहिनम्। कर्मसङ्गेन देहिनम्। तमस्त्वज्ञानजं विद्धि। तमस्त्वज्ञानजं विद्धि। तमस्त्वज्ञानजं विद्धि। मोहनं सर्वदेहिनाम्। मोहनं सर्वदेहिनाम्। मोहनं सर्वदेहिनाम्। प्रमादालस्य निद्राभिः। प्रमादालस्य निद्राभिः। प्रमादालस्य निद्राभिः। तन्निबध्नाति भारत। तन्निबध्नाति भारत। तन्निबध्नाति भारत। सत्त्वं सुखे सञ्जयति। सत्त्वं सुखे सञ्जयति। सत्त्वं सुखे सञ्जयति। रजः कर्मणि भारत। रजः कर्मणि भारत। रजः कर्मणि भारत। ज्ञानमावृत्य तु तमः। ज्ञानमावृत्य तु तमः। ज्ञानमावृत्य तु तमः। प्रमादे सञ्जयत्युत। प्रमादे सञ्जयत्युत। प्रमादे सञ्जयत्युत। रजस्तमश्चाभिभूय। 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 सत्त्वं भवति भारत। सत्त्वं भवति भारत। सत्त्वं भवति भारत। रजः सत्त्वं तमश्चैव। रजः सत्त्वं तमश्चैव। रजः सत्त्वं तमश्चैव। तमः सत्त्वं रजस्तथा। तमः सत्त्वं रजस्तथा। तमः सत्त्वं रजस्तथा। सर्वद्वारेषु देहेऽस्मिन्। सर्वद्वारेषु देहेऽस्मिन्। सर्वद्वारेषु देहेऽस्मिन्। प्रकाश उपजायते। प्रकाश उपजायते। प्रकाश उपजायते। ज्ञानं यदा तदा विद्यात्। ज्ञानं यदा तदा विद्यात्। ज्ञानं यदा तदा विद्यात्। विवृद्धं सत्त्वमित्युत। विवृद्धं सत्त्वमित्युत। विवृद्धं सत्त्वमित्युत। लोभः प्रवृत्तिरारम्भः। लोभः प्रवृत्तिरारम्भः। लोभः प्रवृत्तिरारम्भः। कर्मणामशमस्पृहा। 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 रजस्येतानि जायन्ते। रजस्येतानि जायन्ते। रजस्येतानि जायन्ते। विवृद्धे भरतर्षभा। वृद्धे भरतर्षभा। विवृद्धे भरतर्षभा। अप्रकाशो प्रवृत्तिश्च। अप्रकाशो प्रवृत्तिश्च। अप्रकाशो प्रवृत्तिश्च। प्रमादो मोह एव च। प्रमादो मोह एव च। प्रमादो मोह एव च। तमस्येतानि जायन्ते। तमस्येतानि जायन्ते। तमस्येतानि जायन्ते। विवृद्धे कुरु नन्दन। विवृद्धे कुरु नन्दन। विवृद्धे कुरु नन्दन। यदा सत्त्वे प्रवृद्धे तु। यदा सत्त्वे प्रवृद्धे तु। यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत्। प्रलयं याति देहभृत्। प्रलयं याति देहभृत्। तदोत्तमविदां लोकान्। तदोत्तमविदां लोकान्। तदोत्तमविदां लोकान्। अमलान् प्रतिपद्यते। अमलान् प्रतिपद्यते। अमलान् प्रतिपद्यते। रजसि प्रलयं गत्वा। रजसि प्रलयं गत्वा। रजसि प्रलयं गत्वा। कर्मसङ्गिषु जायते। कर्मसङ्गिषु जायते। कर्मसङ्गिषु जायते। तथा प्रलीनस्तमसि। तथा प्रलीनस्तमसि। तथा प्रलीनस्तमसि। मूढयोनिषु जायते। मूढयोनिषु जायते। मूढयोनिषु जायते। कर्मणः सुकृतस्याहुः। कर्मणः सुकृतस्याहुः। कर्मणः सुकृतस्याहुः। सात्विकं निर्मलं फलम्। सात्विकं निर्मलं फलम्। सात्विकं निर्मलं फलम्। रजसस्तु फलं दुःखम्। रजसस्तु फलं दुःखम्। रजसस्तु फलं दुःखम्। अज्ञानं तमसः फलम्। अज्ञानं तमसः फलम्। अज्ञानं तमसः फलम्। सत्त्वात् सञ्जायते ज्ञानम्। सत्त्वात् सञ्जायते ज्ञानम्। सत्त्वात् सञ्जायते ज्ञानम्। रजसो लोभ एव च। रजसो लोभ एव च। रजसो लोभ एव च। प्रमादमोहौ तमसो। प्रमादमोहौ तमसो। प्रमादमोहौ तमसो। भवतो ज्ञानमेव च। भवतो ज्ञानमेव च। भवतो ज्ञानमेव च। ऊर्ध्वं गच्छन्ति सत्त्वस्थाः। ऊर्ध्वं गच्छन्ति सत्त्वस्थाः। ऊर्ध्वं गच्छन्ति सत्त्वस्थाः। मध्ये तिष्ठन्ति राजसाः। मध्ये तिष्ठन्ति राजसाः। मध्ये तिष्ठन्ति राजसाः। जघन्यगुणवृत्तिस्था। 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 अधो गच्छन्ति तामसाः। अधो गच्छन्ति तामसाः। अधो गच्छन्ति तामसाः। नान्यं गुणेभ्यः कर्तारम्। नान्यं गुणेभ्यः कर्तारम्। नान्यं गुणेभ्यः कर्तारम्। यदा द्रष्टानुपश्यति। यदा द्रष्टानुपश्यति। यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति। गुणेभ्यश्च परं वेत्ति। गुणेभ्यश्च परं वेत्ति। मद्भावं सोऽधिगच्छति। मद्भावं सोऽधिगच्छति। मद्भावं सोऽधिगच्छति। गुणानेतानतीत्यत्रीन्। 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 देही देहसमुद्भवान्। देही देहसमुद्भवान्। देही देहसमुद्भवान्। जन्म मृत्युजरा दुःखैः। जन्म मृत्युजरा दुःखैः। जन्म मृत्युजरा दुःखैः। विमुक्तोऽमृतमश्नुते। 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 अर्जुन उवाच। अर्जुन उवाच। कैर्लिङ्गैस्त्रीन् गुणानेतान्। कैर्लिङ्गैस्त्रीन् गुणानेतान्। कैर्लिङ्गैस्त्रीन् गुणानेतान्। अतीतो भवति प्रभो। अतीतो भवति प्रभो। अतीतो भवति प्रभो। किमाचारः कथं चैतान्। किमाचारः कथं चैतान्। किमाचारः कथं चैतान् त्रीन् गुणानतिवर्तते। त्रीन् गुणानतिवर्तते। त्रीन् गुणानतिवर्तते। श्रीभगवानुवाच। श्रीभगवानुवाच। प्रकाशं च प्रवृत्तिं च। प्रकाशं च प्रवृत्तिं च। प्रकाशं च प्रवृत्तिं च। मोहमेव च पाण्डव। मोहमेव च पाण्डव। मोहमेव च पाण्डव। न द्वेष्टि सम्प्रवृत्तानि। न द्वेष्टि सम्प्रवृत्तानि। न द्वेष्टि सम्प्रवृत्तानि। न निवृत्तानि काङ्क्षति। न निवृत्तानि काङ्क्षति। न निवृत्तानि काङ्क्षति। उदासीनवदासीनो। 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 गुणैर्यो न विचाल्यते। गुणैर्यो न विचाल्यते। गुणैर्यो न विचाल्यते। गुणा वर्तन्त इत्येव। गुणा वर्तन्त इत्येव। गुणा वर्तन्त इत्येव। योऽवतिष्ठति नेङ्गते। योऽवतिष्ठति नेङ्गते। योऽवतिष्ठति नेङ्गते। समदुःखसुखस्वस्थः। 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 समलोष्टाश्मकाञ्चनः। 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 तुल्यप्रिया प्रियो धीरः। तुल्यप्रिया प्रियो धीरः। तुल्यप्रिया प्रियो धीरः। तुल्यनिन्दात्मसंस्तुतिः। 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 मानापमानयोस्तुल्यः। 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 तुल्यो मित्रारिपक्षयोः। तुल्यो मित्रारिपक्षयोः। तुल्यो मित्रारिपक्षयोः। सर्वारम्भपरित्यागी। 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 गुणातीतः स उच्यते। गुणातीतः स उच्यते। गुणातीतः स उच्यते। मां च यो व्यभिचारेण। मां च यो व्यभिचारेण। मां च यो व्यभिचारेण। भक्तियोगेन सेवते। भक्तियोगेन सेवते। भक्तियोगेन सेवते। सगुणान् समतीत्यैतान्। सगुणान् समतीत्यैतान्। सगुणान् समतीत्यैतान्। ब्रह्मभूयाय कल्पते। ब्रह्मभूयाय कल्पते। ब्रह्मभूयाय कल्पते। ब्रह्मणो हि प्रतिष्ठाहम्। ब्रह्मणो हि प्रतिष्ठाहम्। ब्रह्मणो हि प्रतिष्ठाहम्। अमृतस्याव्ययस्य च। अमृतस्याव्ययस्य च। अमृतस्याव्ययस्य च। शाश्वतस्य च धर्मस्य। शाश्वतस्य च धर्मस्य। शाश्वतस्य च धर्मस्य। सुखस्यैकान्तिकस्य च। सुखस्यैकान्तिकस्य च। सुखस्यैकान्तिकस्य च। ॐ तत्सत्। ॐ तत्सत्। इति श्रीमद्भगवद्गीतासु। इति श्रीमद्भगवद्गीतासु। उपनिषत्सु। उपनिषत्सु। ब्रह्मविद्यायां। ब्रह्मविद्यायां। योगशास्त्रे। योगशास्त्रे। श्रीकृष्णार्जुनसंवादे। श्रीकृष्णार्जुनसंवादे। गुणत्रयविभागयोगो नाम। गुणत्रयविभागयोगो नाम। चतुर्दशोऽध्यायः। चतुर्दशोऽध्यायः। Chapter 15, The Yoga of Supreme Person, 20 verses. अथ पञ्चदशोऽध्यायः। अथ पञ्चदशोऽध्यायः। पुरुषोत्तमयोगः। पुरुषोत्तमयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखम्। ऊर्ध्वमूलमधः शाखम्। ऊर्ध्वमूलमधः शाखम्। अश्वत्थम् प्राहुरव्ययम्। अश्वत्थम् प्राहुरव्ययम्। अश्वत्थम् प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि। छन्दांसि यस्य पर्णानि। छन्दांसि यस्य पर्णानि। यस्तं वेद स वेदवित्। यस्तं वेद स वेदवित्। यस्तं वेद स वेदवित्। अधश्चोर्ध्वम्। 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 प्रसृतास्तस्य शाखा। प्रसृतास्तस्य शाखा। प्रसृतास्तस्य शाखा। गुणप्रवृद्धा। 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 विषयप्रवालाः। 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 अधश्च मूलान्यनुसन्ततानि। अधश्च मूलान्यनुसन्ततानि। अधश्च मूलान्यनुसन्ततानि। कर्मानुबन्धीनि। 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 मनुष्यलोके। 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 न रूपमस्येह। न रूपमस्येह। न रूपमस्येह। तथोपलभ्यते। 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 नान्तो न चादिः। नान्तो न चादिः। नान्तो न चादिः। न च सम्प्रतिष्ठा। न च सम्प्रतिष्ठा। न च सम्प्रतिष्ठा। अश्वत्थमेनम्। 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 सुविरूढमूलम्। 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 असङ्गशस्त्रेण। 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 दृढेन छित्त्वा। दृढेन छित्त्वा। दृढेन छित्त्वा। ततः पदं तत्परिमार्गितव्यम्। ततः पदं तत्परिमार्गितव्यम्। ततः पदं तत्परिमार्गितव्यम्। यस्मिन् गता न निवर्तन्ति भूयः। यस्मिन् गता न निवर्तन्ति भूयः। यस्मिन् गता न निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये। तमेव चाद्यं पुरुषं प्रपद्ये। तमेव चाद्यं पुरुषं प्रपद्ये। यतः प्रवृत्तिः प्रसृता पुराणी। यतः प्रवृत्तिः प्रसृता पुराणी। यतः प्रवृत्तिः प्रसृता पुराणी। निर्माणमोहाजितसङ्गदोषा। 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 अध्यात्मनित्या विनिवृत्तकामाः। अध्यात्मनित्या विनिवृत्तकामाः। अध्यात्मनित्या विनिवृत्तकामाः। द्वन्द्वैर्विमुक्ताः। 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 सुखदुःखसंज्ञैः। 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 गच्छन्त्यमूढाः। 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 पदमव्ययं तत्। पदमव्ययं तत्। पदमव्ययं तत्। न तद्भासयते सूर्यो। न तद्भासयते सूर्यो। न तद्भासयते सूर्यो। न शशाङ्को न पावकः। न शशाङ्को न पावकः। न शशाङ्को न पावकः। यद्गत्वा न निवर्तन्ते। यद्गत्वा न निवर्तन्ते। यद्गत्वा न निवर्तन्ते। तद्धाम परमं मम। तद्धाम परमं मम। तद्धाम परमं मम। ममैवांशो जीवलोके। ममैवांशो जीवलोके। ममैवांशो जीवलोके। जीवभूतः सनातनः। जीवभूतः सनातनः। जीवभूतः सनातनः। मनःषष्ठानीन्द्रियाणि। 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 प्रकृतिस्थानि कर्षति। प्रकृतिस्थानि कर्षति। प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति। शरीरं यदवाप्नोति। शरीरं यदवाप्नोति। यच्चाप्युत्क्रामतीश्वरः। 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 गृहीत्वैतानि संयाति। गृहीत्वैतानि संयाति। गृहीत्वैतानि संयाति। वायुर्गन्धानि वाशयात्। वायुर्गन्धानि वाशयात्। वायुर्गन्धानि वाशयात्। श्रोत्रं चक्षुस्पर्शनं च। श्रोत्रं चक्षुस्पर्शनं च। श्रोत्रं चक्षुस्पर्शनं च। रसनं घ्राणमेव च। रसनं घ्राणमेव च। रसनं घ्राणमेव च। अधिष्ठाय मनश्चायम्। अधिष्ठाय मनश्चायम्। अधिष्ठाय मनश्चायम्। विषयानुपसेवते। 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 उत्क्रामन्तं स्थितं वापि। उत्क्रामन्तं स्थितं वापि। उत्क्रामन्तं स्थितं वापि। भुञ्जानं वा गुणान्वितम्। भुञ्जानं वा गुणान्वितम्। भुञ्जानं वा गुणान्वितम्। विमूढा नानुपश्यन्ति। विमूढा नानुपश्यन्ति। विमूढा नानुपश्यन्ति। पश्यन्ति ज्ञानचक्षुषः। पश्यन्ति ज्ञानचक्षुषः। पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनम्। यतन्तो योगिनश्चैनम्। यतन्तो योगिनश्चैनम्। पश्यन्त्यात्मन्यवस्थितम्। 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 यतन्तोऽप्यकृतात्मानो। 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 नैनं पश्यन्त्यचेतसः। नैनं पश्यन्त्यचेतसः। नैनं पश्यन्त्यचेतसः। यदादित्यगतं तेजो। यदादित्यगतं तेजो। यदादित्यगतं तेजो। जगद्भासयतेऽखिलम्। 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 यच्चन्द्रमसि यच्चाग्नौ। यच्चन्द्रमसि यच्चाग्नौ। यच्चन्द्रमसि यच्चाग्नौ। तत्तेजो विद्धि मामकम्। तत्तेजो विद्धि मामकम्। तत्तेजो विद्धि मामकम्। गामाविश्य च भूतानि। गामाविश्य च भूतानि। गामाविश्य च भूतानि। धारयाम्यहमोजसा। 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 पुष्णामि चौषधीः सर्वाः। पुष्णामि चौषधीः सर्वाः। पुष्णामि चौषधीः सर्वाः। सोमो भूत्वा रसात्मकः। सोमो भूत्वा रसात्मकः। सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा। अहं वैश्वानरो भूत्वा। अहं वैश्वानरो भूत्वा। प्राणिनां देहमाश्रितः। प्राणिनां देहमाश्रितः। प्राणिनां देहमाश्रितः। प्राणापानसमायुक्तः। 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 पचाम्यन्नं चतुर्विधम्। पचाम्यन्नं चतुर्विधम्। पचाम्यन्नं चतुर्विधम्। सर्वस्य चाहं हृदि सन्निविष्टो। सर्वस्य चाहं हृदि सन्निविष्टो। सर्वस्य चाहं हृदि सन्निविष्टो। मत्तस्मृतिः। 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 ज्ञानमपोहनं च। ज्ञानमपोहनं च। ज्ञानमपोहनम् च। वेदैश्च सर्वैः। वेदैश्च सर्वैः, वेदैश्च सर्वैः। अहमेव वेद्यो। अहमेव वेद्यो, अहमेव वेद्यो। वेदान्तकृद्वेद। वेदान्तकृद्वेद, वेदान्तकृद्वेद। विदेव चाहम्। विदेव चाहम्, विदेव चाहम्। द्वाविमौ पुरुषौ लोके। द्वाविमौ पुरुषौ लोके, द्वाविमौ पुरुषौ लोके। क्षरश्चाक्षर एव च। क्षरश्चाक्षर एव च, क्षरश्चाक्षर एव च। क्षरः सर्वाणि भूतानि। क्षरः सर्वाणि भूतानि, क्षरः सर्वाणि भूतानि। कूटस्थोऽक्षर उच्यते। कूटस्थोऽक्षर उच्यते, कूटस्थोऽक्षर उच्यते। उत्तमः पुरुषस्त्वन्यः। उत्तमः पुरुषस्त्वन्यः, उत्तमः पुरुषस्त्वन्यः। परमात्मेत्युदाहृतः। परमात्मेत्युदाहृतः, परमात्मेत्युदाहृतः। यो लोकत्रयमाविश्य। यो लोकत्रयमाविश्य, यो लोकत्रयमाविश्य। बिभर्त्यव्यय ईश्वरः। बिभर्त्यव्यय ईश्वरः, बिभर्त्यव्यय ईश्वरः। यस्मात्क्षरमतीतोऽहम्। यस्मात्क्षरमतीतोऽहम्, यस्मात्क्षरमतीतोऽहम्। अक्षरादपि चोत्तमः। अक्षरादपि चोत्तमः, अक्षरादपि चोत्तमः। अतोऽस्मि लोके वेदे च। अतोऽस्मि लोके वेदे च, अतोऽस्मि लोके वेदे च। प्रथितः पुरुषोत्तमः। प्रथितः पुरुषोत्तमः, प्रतिथः पुरुषोत्तमः। यो मामेवमसम्मूढो। यो मामेवमसम्मूढो, यो मामेवमसम्मूढो। जानाति पुरुषोत्तमम्। जानाति पुरुषोत्तमम्, जानाति पुरुषोत्तमम्। स सर्वविद् भजति माम्। स सर्वविद् भजति माम्, स सर्वविद् भजति माम्। सर्वभावेन भारत। सर्वभावेन भारत, सर्वभावेन भारत। इति गुह्यतमं शास्त्रम्। इति गुह्यतमं शास्त्रम्, इति गुह्यतमं शास्त्रम्। इदमुक्तं मया नघ। इदमुक्तं मया नघ, इदमुक्तं मया नघ। एतद्बुद्ध्वा बुद्धिमान् स्यात्। एतद्बुद्ध्वा बुद्धिमान् स्यात्, एतद्बुद्ध्वा बुद्धिमान् स्यात्। कृतकृत्यश्च भारत। कृतकृत्यश्च भारत, कृतकृत्यश्च भारत। ॐ तत्सत्। ॐ तत्सत्। इति श्रीमद्भगवद्गीतासु। इति श्रीमद्भगवद्गीतासु। उपनिषत्सु। उपनिषत्सु। ब्रह्मविद्यायाम्। ब्रह्मविद्यायाम्। योगशास्त्रे। योगशास्त्रे। श्रीकृष्णार्जुनसंवादे। श्रीकृष्णार्जुनसंवादे। पुरुषोत्तमयोगो नाम। पुरुषोत्तमयोगो नाम। पञ्चदशोऽध्यायः। पञ्चदशोऽध्यायः। Chapter 16, The Yoga of Division between the Divine and the Demonical Properties. 24 verses. अथ षोडशोऽध्यायः। अथ षोडशोऽध्यायः। दैवासुरसम्पद्विभागयोगः। दैवासुरसम्पद्विभागयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। अभयं सत्त्वसंशुद्धिः। अभयं सत्त्वसंशुद्धिः, अभयं सत्त्वसंशुद्धिः। ज्ञानयोगव्यवस्थितिः। ज्ञानयोगव्यवस्थितिः, ज्ञानयोगव्यवस्थितिः। दानं दमश्च यज्ञश्च। दानं दमश्च यज्ञश्च। दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्। स्वाध्यायस्तप आर्जवम्। स्वाध्यायस्तप आर्जवम्। अहिंसा सत्यमक्रोधः। अहिंसा सत्यमक्रोधः। अहिंसा सत्यमक्रोधः। त्यागः शान्तिरपैशुनम्। त्यागः शान्तिरपैशुनम्। त्यागः शान्तिरपैशुनम्। दया भूतेष्वलोलुप्त्वम्। दया भूतेष्वलोलुप्त्वम्। दया भूतेष्वलोलुप्त्वम्। मार्दवम् ह्रीरचापलम्। मार्दवम् ह्रीरचापलम्। मार्दवम् ह्रीरचापलम्। तेजः क्षमा धृतिः शौचम्। तेजः क्षमा धृतिः शौचम्। तेजः क्षमा धृतिः शौचम्। अद्रोहो नातिमानिता। अद्रोहो नातिमानिता। अद्रोहो नातिमानिता। भवन्ति सम्पदम् दैवीम्। भवन्ति सम्पदम् दैवीम्। भवन्ति सम्पदम् दैवीम्। अभिजातस्य भारत। अभिजातस्य भारत। अभिजातस्य भारत। दम्भो दर्पोऽभिमानश्च। दम्भो दर्पोऽभिमानश्च। दम्भो दर्पोऽभिमानश्च। क्रोधः पारुष्यमेव च। क्रोधः पारुष्यमेव च। क्रोधः पारुष्यमेव च। अज्ञानम् चाभिजातस्य। अज्ञानं चाभिजातस्य। अज्ञानं चाभिजातस्य। पार्थ सम्पदमासुरीम्। पार्थ सम्पदमासुरीम्। पार्थ सम्पदमासुरीम्। दैवी सम्पद्विमोक्षाय। दैवी सम्पद्विमोक्षाय। दैवी सम्पद्विमोक्षाय। निबन्धायासुरीमता। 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 मा शुचः सम्पदम् दैवीम्। मा शुचः सम्पदम् दैवीम्। मा शुचः सम्पदम् दैवीम्। अभिजातोऽसि पाण्डव। अभिजातोऽसि पाण्डव। अभिजातोऽसि पाण्डव। द्वौ भूतसर्गौ लोकेऽस्मिन्। द्वौ भूतसर्गौ लोकेऽस्मिन्। द्वौ भूतसर्गौ लोकेऽस्मिन्। दैव आसुर एव च। दैव आसुर एव च। दैव आसुर एव च। दैवो विस्तरशः प्रोक्तः। दैवो विस्तरशः प्रोक्तः। दैवो विस्तरशः प्रोक्तः। आसुरं पार्थ मे शृणु। आसुरं पार्थ मे शृणु। आसुरं पार्थ मे शृणु। प्रवृत्तिं च निवृत्तिं च। प्रवृत्तिं च निवृत्तिं च। प्रवृत्तिं च निवृत्तिं च। जना न विदुरासुराः। जना न विदुरासुराः। जना न विदुरासुराः। न शौचं नापि चाचारो। न शौचं नापि चाचारो। न शौचं नापि चाचारो। न सत्यं तेषु विद्यते। न सत्यं तेषु विद्यते। न सत्यं तेषु विद्यते। असत्यमप्रतिष्ठन्ते। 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 जगदाहुरनीश्वरम्। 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 अपरस्परसम्भूतम्। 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 किमन्यत् कामहैतुकम्। किमन्यत् कामहैतुकम्। किमन्यत् कामहैतुकम्। एतां दृष्टिमवष्टभ्य। एतां दृष्टिमवष्टभ्य। एताम् दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः। नष्टात्मानोऽल्पबुद्धयः, नष्टात्मानोऽल्पबुद्धयः। प्रभवन्त्युग्रकर्माणः। प्रभवन्त्युग्रकर्माणः, प्रभवन्त्युग्रकर्माणः। क्षयाय जगतो हिताः। क्षयाय जगतो हिताः, क्षयाय जगतो हिताः। काममाश्रित्य दुष्पूरम्। काममाश्रित्य दुष्पूरम्, काममाश्रित्य दुष्पूरम्। दम्भमानमदान्विताः। दम्भमानमदान्विताः, दम्भमानमदान्विताः। मोहाद्गृहीत्वा सद्ग्राहान्। मोहाद्गृहीत्वा सद्ग्राहान्, मोहाद्गृहीत्वा सद्ग्राहान्। प्रवर्तन्ते शुचिव्रताः। प्रवर्तन्ते शुचिव्रताः, प्रवर्तन्ते शुचिव्रताः। चिन्तामपरिमेयाञ्च। चिन्तामपरिमेयाञ्च, चिन्तामपरिमेयाञ्च। प्रलयान्तामुपाश्रिताः। प्रलयान्तामुपाश्रिताः, प्रलयान्तामुपाश्रिताः। कामोपभोगपरमा। कामोपभोगपरमा, कामोपभोगपरमा। एतावदिति निश्चिताः। एतावदिति निश्चिताः, एतावदिति निश्चिताः। आशापाशशतैर्बद्धाः। आशापाशशतैर्बद्धाः, आशापाशशतैर्बद्धाः। कामक्रोधपरायणाः। कामक्रोधपरायणाः, कामक्रोधपरायणाः। ईहन्ते कामभोगार्थम्। ईहन्ते कामभोगार्थम्, ईहन्ते कामभोगार्थम्। अन्यायेनार्थसञ्चयान्। अन्यायेनार्थसञ्चयान्, अन्यायेनार्थसञ्चयान्। इदमद्य मया लब्धम्। इदमद्य मया लब्धम्, इदमद्य मया लब्धम्। इमं प्राप्स्ये मनोरथम्। इमं प्राप्स्ये मनोरथम्, इमं प्राप्स्ये मनोरथम्। इदमस्तीदमपि मे। इदमस्तीदमपि मे, इदमस्तीदमपि मे। भविष्यति पुनर्धनम्। भविष्यति पुनर्धनम्, भविष्यति पुनर्धनम्। असौ मया हतः शत्रुः। असौ मया हतः शत्रुः, असौ मया हतः शत्रुः। हनिष्ये चापरानपि। हनिष्ये चापरानपि, हनिष्ये चापरानपि। ईश्वरोऽहमहं भोगी। ईश्वरोऽहमहं भोगी, ईश्वरोऽहमहं भोगी। सिद्धोऽहं बलवान् सुखी। सिद्धोऽहं बलवान् सुखी, सिद्धोऽहं बलवान् सुखी। आढ्योऽभिजनवानस्मि। आढ्योऽभिजनवानस्मि, आढ्योऽभिजनवानस्मि। कोऽन्योऽस्ति सदृशो मया। कोऽन्योऽस्ति सदृशो मया, कोऽन्योऽस्ति सदृशो मया। यक्ष्ये दास्यामि मोदिष्य। यक्ष्ये दास्यामि मोदिष्य, यक्ष्ये दास्यामि मोदिष्य। इत्यज्ञानविमोहिताः। इत्यज्ञानविमोहिताः, इत्यज्ञानविमोहिताः। अनेकचित्तविभ्रान्ता। अनेकचित्तविभ्रान्ता, अनेकचित्तविभ्रान्ता। मोहजालसमावृताः। मोहजालसमावृताः, मोहजालसमावृताः। प्रसक्ताः कामभोगेषु। प्रसक्ताः कामभोगेषु, प्रसक्ताः कामभोगेषु। पतन्ति नरकेषु च। पतन्ति नरकेषु च, पतन्ति नरकेषु च। आत्मसम्भाविता स्तब्धाः। आत्मसम्भाविता स्तब्धाः। आत्मसम्भाविता स्तब्धाः। धनमानमदान्विताः। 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 यजन्ते नाम यज्ञैस्ते। यजन्ते नाम यज्ञैस्ते। यजन्ते नाम यज्ञैस्ते। दम्भेनाविधिपूर्वकम्। दम्भेन विधिपूर्वकम्। दम्भेन विधिपूर्वकम्। अहङ्कारम् बलम् दर्पम्। अहङ्कारम् बलम् दर्पम्। अहङ्कारम् बलम् दर्पम्। कामम् क्रोधम् च संश्रिताः। कामम् क्रोधम् च संश्रिताः। कामम् क्रोधम् च संश्रिताः। मामात्मपरदेहेषु। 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 प्रद्विषन्तोऽभ्यसूयकाः। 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 तानहं द्विषतः क्रूरान्। तानहं द्विषतः क्रूरान्। तानहं द्विषतः क्रूरान्। संसारेषु नराधमान्। संसारेषु नराधमान्। संसारेषु नराधमान्। क्षिपाम्यजस्रमशुभान्। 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 आसुरीष्वेव योनिषु। आसुरीष्वेव योनिषु। आसुरीष्वेव योनिषु। आसुरीं योनिमापन्न। आसुरीं योनिमापन्न। आसुरीं योनिमापन्न। मूढा जन्मनि जन्मनि। मूढा जन्मनि जन्मनि। मूढा जन्मनि जन्मनि। मामप्राप्यैव कौन्तेय। मामप्राप्यैव कौन्तेय। मामप्राप्यैव कौन्तेय। ततो यान्त्यधमां गतिम्। ततो यान्त्यधमां गतिम्। ततो यान्त्यधमां गतिम्। त्रिविधं नरकस्येदम्। त्रिविधं नरकस्येदम्। त्रिविधं नरकस्येदम्। द्वारं नाशनमात्मनः। द्वारं नाशनमात्मनः। द्वारं नाशनमात्मनः। कामः क्रोधस्तथा लोभः। कामक्रोधस्तथा लोभः। कामक्रोधस्तथा लोभः। तस्मादेतत्त्रयं त्यजेत्। तस्मादेतत्त्रयं त्यजेत्। तस्मादेतत्त्रयं त्यजेत्। एतैर्विमुक्तः कौन्तेय। एतैर्विमुक्तः कौन्तेय। एतैर्विमुक्तः कौन्तेय। तमोद्वारैस्त्रिभिर्नरः। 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 आचरत्यात्मनः श्रेयः। आचरत्यात्मनः श्रेयः। आचरत्यात्मनः श्रेयः। ततो याति परां गतिम्। ततो याति परां गतिम्। ततो याति परां गतिम्। यः शास्त्रविधिमुत्सृज्य। यः शास्त्रविधिमुत्सृज्य। यः शास्त्रविधिमुत्सृज्य। वर्तते कामकारतः। वर्तते कामकारतः। वर्तते कामकारतः। न स सिद्धिमवाप्नोति। न स सिद्धिमवाप्नोति। न स सिद्धिमवाप्नोति। न सुखं न परां गतिम्। न सुखं न परां गतिम्। न सुखं न परां गतिम्। तस्माच्छास्त्रं प्रमाणन्ते। तस्माच्छास्त्रं प्रमाणन्ते। तस्माच्छास्त्रं प्रमाणन्ते। कार्याकार्यव्यवस्थितौ। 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 ज्ञात्वा शास्त्रविधानोक्तम्। ज्ञात्वा शास्त्रविधानोक्तम्। ज्ञात्वा शास्त्रविधानोक्तम् कर्म कर्तुमिहार्हसि। कर्म कर्तुमिहार्हसि, कर्म कर्तुमिहार्हसि। ॐ तत्सत्। ॐ तत्सत्। इति श्रीमद्भगवद्गीतासु इति श्रीमद्भगवद्गीतासु उपनिषत्सु उपनिषत्सु ब्रह्मविद्यायाम् ब्रह्मविद्यायाम् योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। षोडशोऽध्यायः।